హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ సంతోష్. నేనే భాగవత సప్తాహంలో భాగంగా శ్రీ ధర్మపురి రాఘవదత్త గారి చేత కుక్కట్పల్లిలోని శ్రీ ఇనగంటి ప్రసాదరావు గారి ఇంట్లో రుక్మిణి కళ్యాణం చేయడం జరిగింది. ఈ రుక్మిణి కళ్యాణంలో ముందుగా ఇక్కడ అమ్మవారికి అయ్యవారికి అభిషేకం చేయడం జరిగింది. ఆ అభిషేకాన్ని మీకు ఈరోజు వీడియోలో చూపించబోతున్నాను. देवीं वाचमचर्यन्त देवास्तां विश्वरूपा पशवो वदन्ति सानों द्रेशमोद्युन्दहानादीनुर्वागस्मानुपसुष्टुदयितो अयं मुहूर्तः सुमुहूर्तो वस्तु दैवबलं तदेव लक्ष्मीपदेदे प्रियं स्मरामि यत्र योगेश्वर कृष्णो इत्यमाप्तोदनुत्तरः तत्र श्रीविजयोद्भूतिर्द्वानि तिरुमतिर्मम स्मृते सकलकल्याण भागं मित्रजागते पुरुषस्य नित्यं प्रजां शरणं हरिं सर्वदा सर्वकार्येषु विघ्नस्तस्य जागते शुक्लाम्बरधरं विष्णुं शिवं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं बोधितो यस्सुरासुरैः सर्वविघ्नास्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये श्री सर्वार्थसाधके उमामहेश्वराभ्यां नमः वाणी मम संकल्पो पुण्याहं कर्मणोऽस्तु ఈ మనస్సు కనుక నియంత్రించలేకపోతే ఎంత పూజ చేసినా కానీ కాబట్టి కొద్దిగా మనస్సు మనం ఇక్కడ పెట్టుకుంటే సరిపోతుంది. ఓం కృష్ణాయ నమః. బాలకృష్ణ భగవన్ పరమాత్మనే నమః. ధ్యానం సమర్పయామి. ఆవాహనం సింహాసనం చారుగృహ్యతాం గోకులప్రియా రత్నకచ సింహాసనాబ్దే పుష్పం సమర్పయామి. అదపాదానందయోపాద్యం ముఖే ఆచమనీయం సమర్పయామి. उपचारिक स्नानं आपोहिष्टावयोभवस्थानं ऊर्जेतातन बहिर्णा इत्युच्यसे योगश्चलमोढहस्तस्य भागेनेनः शुद्ध आचमनीयं समर्पयामि. अथ पञ्चामृत स्नानं स्नापयामि. गोपालकृष्णपरब्रह्मणे नमः. ॐ क्षीरेण स्नापयामि. दरिद्रालकृष्णपरब्रह्मणे नमः. ओम स्वादुपवस्थि दिव्याजन्मने स्वादुन्द्राय सुहवीतराम्ने स्वादुमित्राय वरुणाय वायवे बृहस्पतये मदभागमदाभ्यः शर्करया स्नापयामि. गन्धद्वारा अन्ध्रादर्शान्त्यपुष्टाङ्करीषिणी ईश्वरीकं सर्वभूतानां तामियोपक्वये श्रियं गन्धोदकेन स्नापयामि. गन्धोदकस्नानान्तरेण अथ पुष्पोदकम्. ओम योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति. चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति. पुष्पावति प्रसूवति फलिनीरफला उत या फलिनीर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वं हसः फलोदकेन स्नापयामि. अथाभिषेकः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै. ॐ शान्तिः शान्तिः शान्तिः. अथ पुरुषो ह वै नारायणो कामयत प्रजास्तृजेयेति. नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च कं वायुर्ज्योतिराप पृथिवी विश्वस्य धारिणी. नारायणाद् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते. नारायणात् द्वादशादित्या रुद्रावसवः सर्वाणि च छन्दांसि. नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते. ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः या वा पृथिव्यौ च नारायणः कालश्च नारायणः
दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदकं सर्वो यद्भूतं यच्च भव्यो निष्कलो अकार उकार मकार इति तानेकधा समभक्तद्वैत देवमिति यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात् ॐ नमो नारायणे रात्रौ ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्तमेकन्ना नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ भृगुर्वै वारुणिः वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तस्मा एतत्प्रोय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुम्होवाच सतपस्तत्वा विज्ञानं ब्रह्मेति व्यजानात् विज्ञानाद्येव कल्पिमानि तगुम्होवाच सतपोतप्यत सतपस्तत्वा ॐ आनन्दो ब्रह्मेति व्यजानात् आनन्दाद्येव कल्पिमानि भूतानि जायन्ते तदामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागिश्च पूरुषः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भूत्वा अत्यतिष्ठद्दशाङ्गुलौ उदामृतत्वस्येषानः यदन्नेनातिरोहति विष्णुर्विष्णुर्विष्णुर्विष्णुः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो एतावानस्य महिमा अतोऽध्यायागिश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्बोधयत्पुरुषः पादोऽस्येहापवात्मनः ततो विश्वं व्यक्रामत् शासनाशनि अपि तस्मात् विराडजातिता विराजोत्सृजातोऽत्यरिष्यत पश्चात्मतो प्रः यत्पुरुषेण हविषः देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यो ग्रीष्मैक्मश्चरद्रविः सप्तास्यासम्वर्धयः त्रिसप्तसमिदकृतः देवाय यज्ञं तन्वानाः अपद्मं पुरुषं पशुं तैयज्ञं वादि अस्य पश्चाविदुरद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाः वेदं पुरुषं महान्तमो आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् मृतः भवति नान्यपन्था अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिनो परीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यादपति यो देव्यात्मो इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण ॐ शान्तिः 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 गोपालकृष्ण भगवान् की गोपालकृष्ण भगवान् की अथ अभिषेचनस्नानं समर्पयामि अभिषेचनस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि निध आचमनीयं समर्पयामि अथ मलापकर्षकस्नानं पुरुषं पशुं वस्त्रोपवस्त्रार्थे अक्षतां समर्पयामि अक्षिंतలు వేయండి यज्ञोपवीतार्थम् अक्षतां समर्पयामि अलङ्करणार्थे सुगन्धपरिमलद्रव्याणि सर्वेश्वराय नमः सर्वाण्यङ्गानि पूजयामि नमस्करोमि ॐ कृष्णाय नमः చుట్టూ పెట్టండి వీటి మొత్తం ఆయన మంగళ హారతి గై కొనుమా కన్ముల కధిపతి కన్నెమూల గణపతి దశరథ నందన శ్రీరామచంద్ర దశరథ నందన శ్రీరామచంద్ర శ్రీ వెంకటరమణ తిరుమల వాస వెంకటరమణ తిరుమల వాస వాస శివ పరమేశ్వరి అంబ భవాని అంబ పరమేశ్వరి దశరథ నందన శ్రీరామచంద్ర హారతి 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 గై కొనుమా మంగళ హారతి గై కొనుమా హారతి గై కొనుమా మంగళ హారతి గై కొనుమా గురువాయూరప్ప శ్రీకృష్ణ గురువాయూరప్ప. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. ప్లీజ్ సపోర్ట్ మై ఛానల్ అండి. థ్యాంక్ యూ ఎవ్రీవన్.